विश्वतः सोमवृष्णीयं भवावायस्य संगते श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः इति क्षीरेण स्नपयामि दधिक्रावण्णो कार्षं जिष्णोरस्वस्य वाजिनः सुरभिणो मुखाकर्पणायुगं शीतार्षत् इति दध्नात् स्नपयामि सुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्पुना त्वच्छिद्रेण पवित्रेण वसो सूर्यसरश्मिभिः इति आज्येन स्नपयामि मधुवातारताय ते मधुक्षरन्ति सिन्धवः मार्वीर्नः सन्तोषधि मधुनक्तमतोषसि मधुमत्पाद्यविगमृजः मधुदौर्यस्नः पिता मधुमानो वनस्पतिर्मधुमागुम्मस्सु सूर्यः माद्दीर्घः भवन्तु नः इति मधुना स्नपयामि स्वादुः पवस्य दिव्याय जन्मने स्वाधुरिन्द्राय सुहवीति नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पति मधुमामधाभ्य इति सर्करेण स्नपयामि यः फलनीर्या फला पुष्पायाश्च पुष्पणीः बृहस्पतिप्रसूतास्तानो मुञ्जन्तः सः विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः पंचामृत स्नानानन्तरं शुद्धोदक स्नानं समर्पयामि आपोहिष्टामयो भवस्तानुवर्जे तथातनामहेरणाय चक्षसे योऽवश्यवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मता आपोजनयधाचनः विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः पंचामृत स्नानानन्तरं शुद्धोदक स्नानं समर्पयामि ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शिंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च अनियसे च नमो वृक्षेभ्यो अरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाभ्याय च नमः सष्प्याय च फेन्याय च नमः सिकत्याय च घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वदेभ्यो नमस्ते अस्तुरूपेभ्यः कलिङ्गदासं पूर्णं ददाति ब्रह्मणस्वाति देवी तेजो ददाति सम्राजं जगराजं विश्वरियाजनो गृहे लक्ष्मीदासकल्यान्ते दयामातकलिजामसंमङ्गलानि भवन्तु नित्यश्रीवस्तु नित्यमङ्गलानि भवन्तु मंडप सिद्धावाहित सर्वाभ्यो देवताभ्यो सहित श्री महामाया शिवाचंडिका पंचायत देवता सहित कार्तिक मासोत्सवांगत्वेन आवाहित सर्वाभ्यो देवताभ्यो सहित गणपति सुब्रह्मण्य धर्मशास्त्रा सहित श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः इति कर्पूर आनंद नीराजनं दर्शयामि आनन्दनीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव हर शंभो शंकर श्रीमद्रमारमण गोविंदो हरि ओम राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्म ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम ओम तत्सर्वं ओम तत्पुरोर्नमः अंतश्शरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वम् इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवः सुवरोम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवों तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नो शास्ता प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् इति सुवर्णदिव्यमन्त्रपुष्पं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पाप